धराधरी नित्यं पृष्ठं कुरीशुणि ईश्वरी सर्वभूतानां त्वामगन्धपुरीश्याम्। ओं वायव्यदले स्थापये। ॐ वायव्यदले स्थापये। इत्यादिकं कारये। ॐ इत्यादिकं कारये। इति मन्त्रस्य विश्वकर्मारुषि गायत्री छन्द सविता देवता यजमानस्य स्वकामकामकमकवादवते गोमय आविनियोगः। पुष्पाके सम्प्रज्य सम्पूज्य। ओं संकर्षणाय नमः। संकर्षणाय नमः। ओं हव्यवाहनाय नमः। ओं सावित्री नमः। ओं अन्धन्द्राधराधरी सर्वभूतानां त्वामुपोहे श्रियं। ओं नैऋत्यदले स्थापये। ॐ नैऋत्यदले स्थापये। दोषादिकं कारये। कारये। ओं मनुगाय इति मन्त्रस्य विश्वकर्मारुषि गायत्री छन्द सविता देवता यजमानस्य स्वकामकामकृतं उपपातकक्षयोगाय विशुद्ध्यार्थे क्षीरपात्रासाधने अभिनियोगः। ओं पुष्पाके सम्प्रज्य। सम्पूज्य। ओं संकर्षणाय नमः। संकर्षणाय नमः। ओं हव्यवाहनाय नमः। हव्यवाहनाय नमः। ओं सावित्री नमः। सावित्री नमः। ओं नन्द्राधराधरी नित्यपुरुष्ठाङ्करे शृणु ईश्वरी सर्वभूतानां त्वामगन्धपुरीश्याम्। ओं वायव्यदले स्थापये। वायव्यदले स्थापये। ओं ऋष्यादिकं कारये। ओं मनुगाय इति मन्त्रस्य विश्वकर्मारुषि गायत्री छन्द सविता देवता यजमानस्य स्वकामकामकृतं उपवातकक्षयोगाय विशुद्ध्यार्थे ओं दधिपात्रा साधने विनियोगः। ओं पुष्पाके सम्प्रिय। सम्पूज्य। ओं संकर्षणाय नमः। संकर्षणाय नमः। ओं हव्यवाहनाय नमः। हव्यवाहनाय नमः। ओं सावित्री नमः। सावित्री नमः। ओं अन्धन्द्राधराधरी सर्वभूतानां त्वामगन्धपुरीश्याम्। ओं पश्चिमप्रदेश स्थापये। पश्चिमप्रदेशे स्थापये। ऋष्यादिकं कारये। ओं मनुगाय इति मन्त्रस्य विश्वकर्मारुषि गायत्री छन्द सविता देवता यजमानस्य स्वकामकामकृतं उपवातकक्षयोगाय विशुद्ध्यार्थे ओं घृतपात्रा साधने विनियोगः। ओं पुष्पाके सम्प्रज्य। सम्पूज्य। ओं संकर्षणाय नमः। ओं हव्यवाहनाय नमः। ओं सावित्री नमः। ओं अन्धन्द्राधराधरी साङ्गरे सर्वभूतानां त्वामुपोहे। एते गन्धपुष्पे श्मशानवासिनिभ्यो नमः। एते गन्धपुष्पे हराधराय नमः। एते गन्धपुष्पे जटाधराय नमः। एते गन्धपुष्पे सर्वाय कितिमूर्तये नमः। एते गन्धपुष्पे भवाय जलमूर्तये नमः। एते गन्धपुष्पे यजमानपशुमूर्तये नमः। एते गन्धपुष्पे नागजग्ध्युपविधिने नमः। एते गन्धपुष्पे रुद्राय अग्निमूर्तये नमः। एते गन्धपुष्पे उग्राय वायुमूर्तये नमः। एते गन्धपुष्पे भीमाय आकाशमूर्तये नमः। एते गन्धपुष्पे महादेवाय शिवमूर्तये नमः। एते गन्धपुष्पे ईशानाय सूर्यमूर्तये नमः। एते गन्धपुष्पे रुद्राय अग्निमूर्तये नमः। नमः शिवाय सन्ताय कारणं त्रहत्वे निवेदयामि चत्वारं पङ्गति परमेश्वर स्वशक्तिकं शिवाय नमः। এই ভোগটা তো নেই তো।